क्षजः श्रीधर पुण्डरीकाक्षो सर्वदेवस्तुतो हरिः श्रीनरसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता भूधर पुरुषोत्तमः चोलपुत्र प्रिय शांतो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भोवन्तैकमोजगः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानंद गोविंदो विष्णोर्वेंकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेव कवचं सर्वदेव शिखामणिः इति रङ्कीर्तितं यस्य विष्णोर्वदिते सुतः त्रिकाले पटे नित्यं पापं तस्य न विद्यते राजद्वारे पटे अद्घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत् संशयः ऐश्वर्यं राजसनवानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदण्डॄणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्री ब्रह्माण्डपुराणे ब्रह्मनारसंवादे वेङ्कटगिरिमहात्म्ये श्री लक्ष्मी वेङ्कटेशाय नमः नानाविध परिमलपत्रपुष्पाक्षतनामावळि पूजां समर्पयामि हरिणीं सुवर्णरतदश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आवह जातवेद लक्ष्मीं मनभगामिनीं यस्यां हिरण्यं विन्देयङ्गामः संवरुजानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वह्वये श्रीर्मादेवी जुजदा तां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिह वह्वये श्रियं चन्द्रां प्रभासां यतता ज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां ताम्रणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोद बिल्वः तस्य बलानि तपसानदन्तमायान्तरायाश्च बाह्या अलक्ष्मी उपहितवां देवतगः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि रास्मेऽस्मिन् कीर्त्यमद्यं ददातु मे क्षिप्तिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अबोधिमजमद्यं च सर्वाण्यन्नुत मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणी ईश्वरे गुं सर्वभूतानां त्वामिहो वक्वये श्रियं गोतिं वाचः सत्यमशीमहि पशूनागुं रूपमन्यः समयि श्रीशयदां यदः कर्दमेन प्रजाभूतामहि सम्भवकर्दमा श्रियं भाजय मे कुले मातरं पद्ममालिनी आपश्यन्तु सिग्धानि जिक्लेदव समे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गळां पद्ममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह